अथ श्रीविष्णुसहस्रनामस्तोत्रम् यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे विष्णवे नमः भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे विष्णवे उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकम् दैवतम् लोके किम् वाप्येकम् परायणम् स्तुवन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवाशुभम् को धर्मः सर्वधर्मानाम् भवतः परमो मतः किञ्जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात् भीष्म उवाच जगत्प्रभुम् देवदेवमनन्तम् पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यम् भक्त्या पुरुषमव्ययम् ध्यायम् स्तुवन्नमस्यंश्च यजमानस्तमेव च अनादिरिधनम् विष्णुम् सर्वलोकमहेश्वरम् लोकाध्यक्षम् स्तुवन् नित्यम् सर्वदुःखादिगो भवेत् ब्रह्मण्यम् सर्वधर्वज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूतभवोद्भवम् एष मे सर्वधर्माणाम् धर्मोऽधिगतमो मतः यद्भक्त्या पुण्डरीकाक्षंस्तवैरर्चैर्नरः सदा परमय्यो महत्तेजः परमय्यो महत्तपः परमय्यो महद्ब्रह्म परमय्यः परायणम् पवित्राणाम् पवित्र्यो मङ्गलानाम् च मङ्गलम् दैवतम् देवतानाम् च भूतानाम् योग्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयम् यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नामसहस्रम् वे शृणुपापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्या भूतये ॐ विश्वम् विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतकृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानाम् परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम् नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवस्थानुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भूशम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठः स्थविरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्ष लोहिताक्षप्रतर्दनः प्रभूतस्त्रिकपुब्धामो पवित्रम् मङ्गलम् वरम् ईशानः प्राणदः प्राणो ज्येष्ठ श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी दण् मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्शः कृतज्ञः कृतिरात्मवान् स्वेषः शरणम् शर्मा विश्वरेता प्रजाभवः भवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपि रमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमना सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षो वृषकरमा मृषाकृतिः रुद्रो बहुश्रावभ्रुर्विश्वयो निःसृचिश्रवाः अमृतः शाश्वतस्थानुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनम् भोक्ता सहिष्णुर्जगदादिजः कनघो विजयो जेता विश्वयोनिःपुनर्वसुः उपेन्द्रो वामनः प्रांशूरमोगः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्वो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य श्रीमानमेयात्मा महादिथुग महेश्वासो महीभर्ता श्रीनिवासस्वताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्बतिः मरीचिर्दमनोऽहंसस् सुपर्णो भुजगोत्तमः हिरण्यनाभस्तुतपाः पद्मनाभप्रजापतिः अमृदुः सर्वदृक्संंवः सन्धाता सन्धिमां स्थिरः अजो दुर्मर्षणश्चास्ताविश्रुकात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्विवाचस्वतिरुदारथीः अग्रणीर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रम् वृधा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतस्तम् प्रमर्दनः अहः संवर्तको वह्निरणिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः विश्वदु, सत्कर्ता सत्कृतस्ता दुर्जन्धुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपरवा वृषोधरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपश् शिपिविष्टः प्रकाशिनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुरभास्वरद्युतिः अमृतांशूद्भवो भानुः शशबिन्दुसुरेश्वरः औषधम् जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामवृत्कान्तः कामः कामप्रद प्रभुः नैकमायो महाशनः व्यक्तरूपश्च सहस्रजितन्तजित इष्टो विशिष्टः शिष्टेष्ट शिखण्डी नौषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वा अपान्निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः स्कन्दस्कन्दधरोधुर्यो वरदो वायुवाहनः वासुदेवो बृहद् भानूरादिदेवः पुरन्दरः अशोकस्तारणस्तारशूरः शौरिरजनेश्वरः अनुकूलश्शतावरतः पद्मीपद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्वः शरीरभृत महर्धिर्वो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दाोदरः सह महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देव श्रीगरव परमेश्वरः करणम् कारणम् करता विकरता गहनो गुहः व्यवसायोऽ व्यवस्थानः संस्थानस्थानदोद्धुवः परर्भिः परमस्पष्टः पुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमताम् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगणवशत्रुघ्नो व्याप्तो वायुरथोक्षयः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानुः प्रमाणम् बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामहः नक्षत्रणेमिर्नक्षत्रे क्षमः क्षामः समीहनः यज्ञयुज्जो महेजश्च क्रपुः सत्रम् सताम् गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः मनोहरो जितः क्रोधो वीरबाहुर्विदारणः स्वापन स्ववशो व्यापी नैकात्मा नैककर्म कृतः वत्सरो वत्सलो वत्से रत्नगर्बोधनीश्वरः धर्मगुब्धर्मकृद्धर्मी गुद्धर्म गुद्धर्म सदसक्षरमक्षरम् अविज्ञाता सहस्रांशिर्विधाता कृतलक्षणः गभस्तिरेमिः सत्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवहृद्गुरुः उत्तरो गोपतिरगोक्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः विनयो विनयोजयः सत्यसन्धो दासारः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिर्नन्तात्मा महोदतिशयोऽन्तकः अजो महार्हस्वाभाव्योजितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः दिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत महाबराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधास्वाङ्गोदितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान्भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसप्तमः सुधन्वाखण्डपरशुरदारुणो द्रविणः प्रदः दिवि स्पृक् सर्वदुर्व्यासो वाचस्पतिरयो निजः त्रिसामासामगः सामनिर्वाणम् भेषजम् विशा सन्न्यासकृच्छमश्शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदस्रष्टा पूदः कुवलेशयः गोहितो गोपतिरगोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमपृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमताम्बरः श्रीरश्रीश्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वक्षः स्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्नसंशयः उदीर्णस्वर्वतश्चक्षूरणीशः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकशोपनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः कालने कालनेमिनिहावीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देश्यवपुर्विष्णुर्वीरोनन्दो धनञ्जयः ब्रह्मण्यो ब्रह्म कृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मण्यो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेटा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणः प्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासस्वयामुनः मुनः भूतावासो वासुदेवः सर्वासुनिलयो नलः दर्पहा दर्पदो दृप्तो दुर्दरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एको नैकः सवः कः किम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो भृताशीरचलश्चलः अमानीमानदो मान्यो लोकस्वामी स्वामी त्रिलोकधृक सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजोपृषोद्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रहो नैक शृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुरभावश्चतुर्वेदविदेकपात् समावरतो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभाङ्गो लोकसारङ्गस्तु तन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो परको वाजसनशृङ्गे जयन्तः सर्वविज्जये सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारदो महागरतो महाभूतो महानिधिः कुमुदः कुन्दरः पुन्दः परजन्यः पावनोऽनिलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतो मुखः सुरवः सुव्रतः सिद्धः शत्रुजिच्छत्रुदा पुनः न्यग्रोधोऽद्म्बरोष्वत्थश्चाणूराद्रणिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तविधाः सप्तवाहनः अमूर्तिरनगोचिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कुशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वस्यः प्राग्वंशो वंशवर्धनः कथितो योगे योगेश सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः नियन्ता नियमो यमः सत्त्ववान्सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियाहोर्ह प्रियकृत्प्रीतिवर्धनः विहाय स गतिर्ज्योतिर्सुरुजिर्हुत भुग्विभुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामरसि लोकाधिष्ठानमद्भुतः सनात्सनातनतमः कपिल कपिलप्रयः स्वस्तिदः स्वस्ति कृत्स्वस्ति स्वस्ति स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्रे विक्रम्यूर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशरो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुःस्कृतिः पुण्यो दुःस्वप्ननाशनः वीरहारक्षणस्सन्दो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युरुभयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गतः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारणि लयो पुष्पः सः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणद प्रणवः पनः प्रमाणम् प्राणनिलयः प्राणजीवनः तत्त्वम् तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहुनः यज्ञवृद्यज्ञकृद्यज्ञि यज्ञभुव्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्य मन्नमन्नादेव च आत्मयो निःस्वयञ्जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खबु नन्दकीचक्रीशान्वा सर्वप्रहरणायुधः सर्वप्रहरणायुध ओम् नम इति